मित्रों नमस्कार। आज पाप मोचनी एकादशी के दिन गरुड़ पुराण में वर्णित शतापराधि स्तोत्रम का पाठ श्रवण करने से जाने अनजाने में किए गए 100 पापों का शमन होता है। आइए पाठ शुरू करते हैं। शतापराध स्तोत्रम। नारद उवाच नापराधाश्चरेत् क्वापि विष्णोर्देवस्य चक्रिणः इति त्वयोदितं पूर्वं तानाचक्ष्वममाधुना ज्ञात्वैव निवर्तन्ते पंडिताः पापबुद्धितः तस्मात् तत्कर्तृकानाहुर्माधवो यैर्न तुष्यति। ब्रह्मोवाच अपराधसहस्राणि क्रियन्ते हर्निशं नरैः वक्तुं तान् कः क्षमो लोके तस्मान्मुख्यानहं ब्रुवे। ज्ञात्वा वै विनिवर्तन्ते पंडिताः पापमार्गतः निवृत्तिं मानवा यान्ति तद्विष्णोः परमं पदम्। अस्नात्वा देवपूजायाः करणं शङ्कया विना देवालये प्रवेशश्च दीपहीनालयेऽपि च अप्रक्षालितपादश्च प्रवेशोऽभिमुखा गतिः। गोमयाननुलिप्ते च देशे देवस्य पूजनम् अप्रक्षाल्य च पुष्पाणि प्रक्षाल्य तुलसीं विभो। प्रलपन् देवता पूजा गन्धवर्जितपूजनम् अघण्टा देवतार्चा च मुखफूत्कृतवह्निना धूपार्तिकार्पणं विष्णोः स्तोत्रपाठं विना तथा निर्माल्योद्वासनं वस्त्रा शोधिताग्र्योदकाहृतिः। अग्र्योदकेन रक्षाया पतनं चाभिषेचनम् अग्र्योदके नखस्पर्शे जानुजङ्घावलम्बनम् देवोपकरणस्पर्शः पदा नारीनरैस्तथा अधूतवस्त्रैरस्नातैर्नैवेद्यस्यापि पाचनम् अनाच्छाद्य तु कुम्भस्य मुखमग्र्योदकाहृतिः। अभक्ष्यभक्षणं विष्णोरभक्षस्य निवेदनम् केशश्मश्रुनखस्पर्श हस्ताभ्यां देवस्पर्शनम् अन्यावशिष्टवस्त्रस्य देवतानां समर्पणम् हीनवस्त्रार्पणं विष्णोर्नीलवस्त्रसमर्पणम् अधूतवस्त्रपूजा च निषिद्धान्ननिवेदनम् अष्टाक्षरोपदेशाच्च ऋते देवार्चनं तथा चौर्याहृतानां पुष्पाणां देवानां च समर्पणम् अन्यावशिष्टपर्युष्टम्लानपुष्टसमर्पणम् छिन्नभिन्नातिरिक्तानां पुष्पाणां च समर्पणम् स्वाङ्गभूगलितानां च नृकिन्तनां समर्पणम् वस्त्रार्कैरण्डपत्रेष्वाहृतानां समर्पणम् निर्गन्धकुसुमानां च तुलसीरहितार्चनम् लोकवार्तां वदन् विष्णोर्निर्मालस्य विजर्जनम् अर्चने वर्जनं षट्क मुद्राणां मुनिसत्तम एरण्डतैलदीपश्च पञ्चसंस्कारवर्जनम् भूत्वा शून्यललाटश्च देवतायाः प्रपूजनम् शाम्येन शङ्कराद्यैश्च पूजा वा शमकालतः तुलसीपद्माक्षमालानां तथा कण्ठे त्वधारणम् उत्तरीयपरित्यागः पवित्रग्रन्थिवर्जनम् अकक्षः पुच्छकच्छो वा देवतायाः प्रपूजनम् पाखण्डीनां च संसर्गो दुःशास्त्राभ्यास एव च नरस्तुतीनां श्रवणं नरस्तुत्या च जीवनम् पूज्यस्तुतिपरित्यागः सच्छस्त्राभ्यासवर्जनं श्रवणं विष्णुनिन्दाया गुरुनिन्दाश्रुतिस्तथा सत्पुरुषनिन्दाश्रवणं सच्छास्त्रस्यापि नारद देवस्य पूजासमये बालानां लालनं तथा व्यासङ्गो देवतार्चायां केशादीनां विसर्जनम् आज्याभिघारहीनस्य नैवेद्यस्य समर्पणम् आलस्याद्देवपूजा च तुच्छीकृत्य तथा विभो मलं बद्ध्वा देवपूज्यार्जीर्णेनार्चितं विभो
देवस्य पूजासमये विदित्वा गमनं सताम् अनुभित्युत्थानमार्याणां परित्यागस्य कर्मणां षठत्वाच्छ्रवणं विष्णोः कथायाः पुरुषर्षभ पुराणश्रुतिसमये ताम्बूलादेश्च चर्वणं गुरोः समासनारूढः पुराणश्रवणं तथा अश्रद्धया पुराणस्य श्रवणं कथनं तथा दिनापनयनं लोकवार्तया गृहचिन्तया नमस्कारात् परं विष्णोर्धूलिधूतावधूनना आर्धवस्त्रेण देवस्य पूजायाः करणं तथा एकादशी परित्यागः पर्वमैथुनमेव च पुंसूक्तम् पठित्वा च देवपूजासमापनम् आदावन्ते सहस्राणां नाम्नां पाठविवर्जिताम् अहुत्वा वाप्य दत्त्वा वा भोजनं ऋषिसत्तम पुण्यकालातिशयित देवपूजासमर्पणं भोगे निवेदितान्नस्य ह्यन्यदेवार्पितस्य च विष्णोश्च स्थानरहितो ग्रामवासश्च पण्डितः शतसङ्गमविहीने च विष्णवन्यन्नामधारणं नित्यं सकामपूजा च देवोपकरणैस्तथा संसारयात्राकरणं तथा वै देवमन्दिरे शयने मिथुनीभावः शङ्खवर्जितपूजनं देवताभिमुखः पादप्रसारो मुनिसत्तम अवृन्दावनगेहे च वासो व्रतव्यतिक्रमः तुलामकरमेषेषु प्रातः स्नानविवर्जितं पूजान्ते देवदेवस्य मुखवस्त्रासमर्पणं ब्रह्मपारपरस्तोत्रा पठनं त्विति नारद अपराधशतं चैतन् महानर्थस्य साधनं ज्ञात्वा पुंसां परित्याज्यं विष्णोः प्रीतिमिहेच्छता अन्यथा नरकं याति विष्णोर्मार्गं न पश्यति शतापराधमध्यायुं यो वा पठति नित्यशः तस्यापराधशतकं सहते विष्णुरव्ययः विष्णोर्नामसहस्रं तु यो वा पठति नित्यशः तस्य पुण्यफलं धत्ते पठतस्तु दयानिधिः। श्रीगरुड़पुराणे ब्रह्मनारद संवादे शतापराधस्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। विष्णोरष्टोत्तरशतनामस्तोत्रम्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापहः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्भर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषसायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः
रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम्। सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमापुनुयात्। श्री विष्णोः अष्टोत्तरशतनाम स्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। मित्रों नमस्कार। आज पाप मोचनी एकादशी के दिन गरुड़ पुराण में वर्णित शतापराधि स्तोत्रम का पाठ श्रवण करने से जाने अनजाने में किए गए 100 पापों का समन होता है। आइए पाठ शुरू करते हैं। शतापराधस्तोत्रम। नारद उवाच नापराधाश्चरेत् क्वापि विष्णोर्देवस्य चक्रिणः इति त्वयोदितं पूर्वं तानाचक्ष्वममाधुना ज्ञात्वैव निवर्तन्ते पंडिताः पापबुद्धितः तस्मात् तत्कर्तृका नाहुर्माधवो यैर्न तुष्यति। ब्रह्मोवाच अपराधसहस्राणि क्रियन्ते हर्निशं नरैः वक्तुं तान् कः क्षमो लोके तस्मान्मुख्यानहं ब्रुवे। ज्ञात्वा वै विनिवर्तन्ते पंडिताः पापमार्गतः निवृत्तिं मानवा यान्ति तद्विष्णोः परमं पदम्। अस्नात्वा देवपूजायाः करणं शङ्कया विना देवालये प्रवेशश्च दीपहीनालयेऽपि च अप्रक्षालितपादश्च प्रवेशोऽभिमुखा गतिः। गोमयाननुलिप्ते च देशे देवस्य पूजनम् अप्रक्षाल्य च पुष्पाणि प्रक्षाल्य तुलसीं विभो प्रलपन् देवता पूजा गन्धवर्जितपूजनम् अघण्टा देवतार्चा च मुखफूत्कृतवह्निना धूपार्तिकार्पणं विष्णोः स्तोत्रपाठं विना तथा निर्माल्योद्वासनं वस्त्रा शोधिताग्र्योदकाहृतिः अग्र्योदकेन रक्षाया पतनं चाभिषेचनम् अग्र्योदकेन खस्पर्शे जानुजङ्घावलम्बनं देवोपकरणस्पर्शः पदानारीनरैस्तथा अधूतवस्त्रैरस्नातैर्नैवेद्यस्यापि पाचनम् अनाच्छाद्य तु कुम्भस्य मुखमग्र्योदकाहृतिः अभक्ष्यभक्षणं विष्णोरभक्षस्य निवेदनम् केशश्मश्रुनखस्पर्श हस्ताभ्यां देवस्पर्शनम् अन्यावशिष्टवस्त्रस्य देवतानां समर्पणम् हीनवस्त्रार्पणं विष्णोर्नीलवस्त्रसमर्पणम् अधूतवस्त्रपूजा च निषिद्धान्ननिवेदनम् अष्टाक्षरोपदेशाच्च ऋते देवार्चनं तथा चौर्याहृतानां पुष्पाणां देवानां च समर्पणम् अन्यावशिष्टपर्युष्टम्लानपुष्टसमर्पणम् छिन्नभिन्नातिरिक्तानां पुष्पाणां च समर्पणम् स्वाङ्गभूगलितानां च नृकिन्तनां समर्पणम् वस्त्रार्कैरण्डपत्रेष्वाहृतानां समर्पणम् निर्गन्धकुसुमानां च तुलसीरहितार्चनम् लोकवार्तां वदन् विष्णोर्निर्मालस्य विजर्जनम् अर्चने वर्जनं षट्क मुद्राणां मुनिसत्तम एरण्डतैलदीपश्च पञ्चसंस्कारवर्जनं भूत्वा शून्यललाटश्च देवतायाः प्रपूजनं शाम्येन शङ्कराद्यैश्च पूजा वा शमकालतः तुलसीपद्माक्षमालानां तथा कण्ठे त्वधारणम् उत्तरीयपरित्यागः पवित्रग्रन्थिवर्जनम् अकक्षः पुच्छकच्छो वा देवतायाः प्रपूजनम्
पाखण्डीनां च संसर्गो दुःशास्त्राभ्यास एव च नरस्तुतीनां श्रवणं नरस्तुत्या च जीवनं पूज्यस्तुतिपरित्यागः सच्छस्त्राभ्यासवर्जनं श्रवणं विष्णुनिन्दाया गुरुनिन्दाश्रुतिस्तथा सत्पुरुषनिन्दाश्रवणं सच्छास्त्रस्यापि नारद देवस्य पूजासमये बालानां लालनं तथा व्यासंगो देवतार्चायां केशादीनां विसर्जनम् आज्याभिगारहीनस्य नैवेद्यस्य समर्पणम् आलस्याद्देवपूजा च तुच्छीकृत्य तथा विभो मलं बद्ध्वा देवपूज्यार्जीर्णेनार्चितं विभो देवस्य पूजासमये विदित्वा गमनं सताम् अनुभित्युत्थानमार्याणां परित्यागस्य कर्मणां षठत्वाच्छ्रवणं विष्णोः कथायाः पुरुषर्षभ पुराणश्रुतिसमये ताम्बूलादेश्च चर्वणं गुरोः समासनारूढः पुराणश्रवणं तथा अश्रद्धया पुराणस्य श्रवणं कथनं तथा दिनापनयनं लोकवार्तया गृहचिन्तया नमस्कारात् परं विष्णोर्धूलिधूतावधूनना आर्धवस्त्रेण देवस्य पूजायाः करणं तथा एकादशी परित्यागः पर्वमैथुनमेव च पुंसूक्तमपठित्वा च देवपूजासमापनम् आदावन्ते सहस्राणां नाम्नां पाठविवर्जिताम् अहुत्वा वाप्यदत्त्वा वा भोजनं ऋषिसत्तम पुण्यकालातिशयित देवपूजासमर्पणं भोगे निवेदितान्नस्य ह्यन्यदेवार्पितस्य च विष्णोश्च स्थानरहितो ग्रामवासश्च पण्डितः शतसङ्गमविहीने च विष्णवन्यन्नामधारणं नित्यं सकामपूजा च देवोपकरणैस्तथा संसारयात्राकरणं तथा वैदेवमन्दिरे शयने मिथुनीभावः शङ्खवर्जितपूजनं देवताभिमुखः पादप्रसारो मुनिसत्तम अवृन्दावनगेहे च वासो व्रतव्यतिक्रमः तुलामकरमेषेषु प्रातः स्नानविवर्जितं पूजान्ते देवदेवस्य मुखवस्त्रासमर्पणं ब्रह्मपारपरस्तोत्रा पठनं त्विति नारद अपराधशतं चैतन् महानर्थस्य साधनं ज्ञात्वा पुंसां परित्याज्यं विष्णोः प्रीतिमिहेच्छता अन्यथा नरकं याति विष्णोर्मार्गं न पश्यति शतापराधमध्यायुं यो वा पठति नित्यशः तस्यापराधशतकं सहते विष्णुरव्ययः विष्णोर्नामसहस्रं तु यो वा पठति नित्यशः तस्य पुण्यफलं धत्ते पठतस्तु दयानिधिः। श्री गरुड़पुराणे ब्रह्मनारद संवादे शतापराधिस्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। विष्णोरष्टोत्तरशतनामस्तोत्रम् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परसुधारी विश्वात्मा कृष्णः कलिमलापहः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्भर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः
क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषसायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमापुनुयात्। श्री विष्णोः अष्टोत्तरशतनाम स्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। मित्रों नमस्कार। आज पाप मोचनी एकादशी के दिन गरुड़ पुराण में वर्णित शतापराधि स्तोत्रम का पाठ श्रवण करने से जाने अनजाने में किए गए 100 पापों का समन होता है। आइए पाठ शुरू करते हैं। शतापराधस्तोत्रम। नारद उवाच नापराधाश्चरेत् क्वापि विष्णोर्देवस्य चक्रिणः इति त्वयोदितं पूर्वं तानाचक्ष्वममाधुना ज्ञात्वैव निवर्तन्ते पंडिताः पापबुद्धितः तस्मात् तत्कर्तृका नाहुर्माधवो यैर्न तुष्यति। ब्रह्मोवाच अपराधसहस्राणि क्रियन्ते हर्निशं नरैः वक्तुं तान् कः क्षमो लोके तस्मान्मुख्यानहं ब्रुवे। ज्ञात्वा वै विनिवर्तन्ते पंडिताः पापमार्गतः निवृत्तिं मानवा यान्ति तद्विष्णोः परमं पदम्। अस्नात्वा देवपूजायाः करणं शङ्कया विना देवालये प्रवेशश्च दीपहीनालयेऽपि च अप्रक्षालितपादश्च प्रवेशोऽभिमुखा गतिः। गोमयाननुलिप्ते च देशे देवस्य पूजनम् अप्रक्षाल्य च पुष्पाणि प्रक्षाल्य तुलसीं विभो। प्रलपन् देवता पूजा गन्धवर्जितपूजनम् अघण्टा देवतार्चा च मुखफूत्कृतवह्निना धूपार्तिकार्पणं विष्णोः स्तोत्रपाठं विना तथा निर्माल्योद्वासनं वस्त्रा शोधिताग्र्योदकाहृतिः। अग्र्योदकेन रक्षाया पतनं चाभिषेचनम् अग्र्योदके नखस्पर्शे जानुजङ्घावलम्बनं देवोपकरणस्पर्शः पदा नारीनरैस्तथा अधूतवस्त्रैरस्नातैर्नैवेद्यस्यापि पाचनम् अनाच्छाद्य तु कुम्भस्य मुखमग्र्योदकाहृतिः। अभक्ष्यभक्षणं विष्णोरभक्षस्य निवेदनम् केशश्मश्रुनखस्पर्श हस्ताभ्यां देवस्पर्शनम् अन्यावशिष्टवस्त्रस्य देवतानां समर्पणम् हीनवस्त्रार्पणं विष्णोर्नीलवस्त्रसमर्पणम् अधूतवस्त्रपूजा च निषिद्धान्ननिवेदनम् अष्टाक्षरोपदेशाच्च ऋते देवार्चनं तथा चौर्याहृतानां पुष्पाणां देवानां च समर्पणम् अन्यावशिष्टपर्युष्टम्लानपुष्टसमर्पणम् छिन्नभिन्नातिरिक्तानां पुष्पाणां च समर्पणम् स्वाङ्गभूगलितानां च नृकिन्तनां समर्पणम्
वस्त्रार्कैरण्डपत्रे स्वाहृतानां समर्पणं निर्गन्धकुसुमानां च तुलसीरहितार्चनं लोकवार्तां वदन् विष्णोर्निर्मालस्य विजर्जनम् अर्चने वर्जनं षट्क मुद्राणां मुनिसत्तम एरण्डतैलदीपश्च पञ्चसंस्कारवर्जनं भूत्वा शून्यललाटश्च देवतायाः प्रपूजनं शाम्येन शङ्कराद्यैश्च पूजा वा शमकालतः तुलसीपद्माक्षमालानां तथा कण्ठे त्वधारणम् उत्तरीयपरित्यागः पवित्रग्रन्थिवर्जनम् अकक्षः पुच्छकच्छो वा देवतायाः प्रपूजनं पाखण्डीनां च संसर्गो दुःशास्त्राभ्यास एव च नरस्तुतीनां श्रवणं नरस्तुत्या च जीवनं पूज्यस्तुतिपरित्यागः सच्छस्त्राभ्यासवर्जनं श्रवणं विष्णुनिन्दाया गुरुनिन्दाश्रुतिस्तथा सत्पुरुषनिन्दाश्रवणं सच्छास्त्रस्यापि नारद देवस्य पूजासमये बालानां लालनं तथा व्यासङ्गो देवतार्चायां केशादीनां विसर्जनम् आज्याभिघारहीनस्य नैवेद्यस्य समर्पणम् आलस्याद्देवपूजा च तुच्छीकृत्य तथा विभो मलं बद्ध्वा देवपूज्यार्जीर्णेनार्चितं विभो देवस्य पूजासमये विदित्वा गमनं सताम् अनुभित्युत्थानमार्याणां परित्यागश्च कर्मणां षठत्वाच्छ्रवणं विष्णोः कथायाः पुरुषर्षभ पुराणश्रुतिसमये ताम्बूलादेश्च चर्वणं गुरोः समासनारूढः पुराणश्रवणं तथा अश्रद्धया पुराणस्य श्रवणं कथनं तथा दिनापनयनं लोकवार्तया गृहचिन्तया नमस्कारात् परं विष्णोर्धूलिधूतावधूनना आर्धवस्त्रेण देवस्य पूजायाः करणं तथा एकादशी परित्यागः पर्वमैथुनमेव च पुंसूक्तमपठित्वा च देवपूजासमापनम् आदावन्ते सहस्राणां नाम्नां पाठविवर्जिताम् अहुत्वा वाप्य दत्त्वा वा भोजनं ऋषिसत्तम पुण्यकालातिशयित देवपूजासमर्पणं भोगे निवेदितान्नस्य ह्यन्यदेवार्पितस्य च विष्णोश्च स्थानरहितो ग्रामवासश्च पण्डितः शतसङ्गमविहीने च विष्णवन्यन्नामधारणं नित्यं सकामपूजा च देवोपकरणैस्तथा संसारयात्राकरणं तथा वैदेवमन्दिरे शयने मिथुनीभावः शङ्खवर्जितपूजनं देवताभिमुखः पादप्रसारो मुनिसत्तम अवृन्दावनगेहे च वासो व्रतव्यतिक्रमः तुलामकरमेषेषु प्रातः स्नानविवर्जितं पूजान्ते देवदेवस्य मुखवस्त्रासमर्पणं ब्रह्मपारपरस्तोत्रा पठनं त्विति नारद अपराधशतं चैतन् महानर्थस्य साधनं ज्ञात्वा पुंसां परित्याज्यं विष्णोः प्रीतिमिहेच्छता अन्यथा नरकं याति विष्णोर्मार्गं न पश्यति शतापराधमध्यायुं यो वा पठति नित्यशः तस्यापराधशतकं सहते विष्णुरव्ययः विष्णोर्नामसहस्रं तु यो वा पठति नित्यशः तस्य पुण्यफलं धत्ते पठतस्तु दयानिधिः। श्रीगरुड़पुराणे ब्रह्मनारद संवादे शतापराधस्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। विष्णोरष्टोत्तरशतनामस्तोत्रम्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापहः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः
ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्भर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषसायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः शाम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमापुनुयात्। श्री विष्णोः अष्टोत्तरशतनाम स्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।